कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिलदैवतमौळिमणे शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमतेर्जनताभिमतादिकदानरतात् परदेवतया गदितान्निगमैः कमलादयितान्न परङ्कलये। कलवेणुरवावशगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परङ्कलये। अभिरामगुणाकरदाशरदे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेवदया जलधे। अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्भुरुहं रजनीचरराजतमो मिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वजनं च सुखाय ममोघशरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरदस्ते पदाम्भोजयुग्मप्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अहं दूरदस्ते पदाम्भोजयुग्मप्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषानशेषान् विहितान् हरे क्षमस्तत्त्वं क्षमस्तत्त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषानशेषान् विहितान् हरे क्षमस्तत्त्वं क्षमस्तत्त्वं शेषशैलशिखामणे। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीम्। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीम्। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामीन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणौ प्रपद्ये। आनूपुरार्पितसुजातसुगन्धिपुष्पसौरभ्यसौरभगरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणौ प्रपद्ये। सद्यो विकापि समुदित्वरसान्द्ररागसौरभ्यनिर्भरसरोरुहव साम्यवार्तां सम्यक् सुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वज सुधाकलशातपत्रवज्राङ्कुशाम्बुरः कल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपारिजातपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ
उद्यन्नखांशि विरुदस्त शशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सप्रेम भीति कमलाकर पल्लवाभ्यां संवाहनेऽपि सपदिक्लममादधानौ कान्ताववाव्यन सगोचर सौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये लक्ष्मी महीतदनुरूप निजानुभाव नीलादिदिव्यमहिषीकर पल्लवानाम् आरुण्य संक्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये नित्यानमद्विति शिवादि किरीटकोटि प्रत्युब्धदीप्त नवरत्न महप्ररोहै नीराजनाविधि मुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये विष्णोपदे परमैत्युदित प्रशंसौ यो मध्व उत्स इति भोग्यतयाप्युपात्तौ भूयस्थतेति तव पाणितलप्रतिष्ठौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये पार्थाय तत्सदृशतार्धिना त्वयैव यो दर्शितौ स्वचरणौ चरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये मन्मूर्धिकाळीयफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये आम्लानहृष्य दवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिल मनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविवशिशोरमृतायमानौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सत्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयादृगञ्चलेन सौम्योपयन्तृमुनिनामवदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेतया स्फुरन्त्याः नित्याश्रिताय निरवद्य गुणाय तुभ्यं स्यां किं करो वृषगिरीश न जातु मह्यं श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयव सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम् आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्त्यामृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिनाम् कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् सद्भ्रूषाम्बुरहेतिनां सुषवावहमूर्तये सर्वार्थशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् श्रीमत्सुन्दरजामातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। ॐ नमो वेङ्कटेशाय।